नमस्कार मित्राणि शुभसन्ध्या। OSSTT 20-21 ये विद्यार्थिनः सन्ति तेषां कृते सत्रमिदम् अत्यन्तं महत्त्वपूर्णम् अस्ति। सत्रेऽस्मिन् वयं चर्चां कुर्मः संस्कृतभाषायाः महत्त्वं पुनश्च भाषाकौशलानां सम्पर्के ये खलु महत्त्वपूर्णगुरुत्वपूर्णप्रश्नाः सन्ति तेषां सम्पर्के। इमे प्रश्नाः अपि विगतेषु वर्षेषु अपि परीक्षाप्रश्नपत्रेषु अपि आसीत्। अतः भवन्तः ध्यानेन सहितं सत्रं पश्यन्तु। पुनश्च येषां प्रश्नानां भवन्तः सम्यक् उत्तरम् अपि जानन्ति तेषामपि उत्तराणि अपि अधोभागे कामेण्ट् बाक्स् मध्ये अपि लिखन्तु। तर्हि प्रारम्भं कुर्मः अस्माकं OSSTT 20-21 प्रथमम् अभ्यासप्रश्नपत्रमेव। प्रथमं प्रश्नम् अस्ति डेस् व्याकरणं स्मृतं। डेस् व्याकरणं स्मृतं घ्राणं मुखं श्रोत्रं चक्षुः। अत्र सम्यक् उत्तरं भवति मुखं व्याकरणं स्मृतम् इति वाक्यं प्रसिद्धम् अस्ति। अतः अत्र सम्यक् उत्तरं भवति ऑप्शन बी मुखम् इति। परवर्ती प्रश्नं प्रति गच्छामः। व्यावहारिकं व्याकरणं किम् उच्यते? ऐन्द्रव्याकरणं, छन्दव्याकरणं, चान्द्रव्याकरणं, कौमारव्याकरणं। यदि सम्यक् उत्तरं यत्र चिन्तयामः यत्र सम्यक् उत्तरं भवति छन्दव्याकरणम् इति। व्यावहारिकव्याकरणं छन्दव्याकरणम् इति उच्यते। प्रथमव्याकरणम् ऐन्द्रव्याकरणं, किन्तु व्यावहारिकव्याकरणं छन्दव्याकरणम् एव उच्यते। परवर्ती प्रश्नं प्रति गच्छामः। एतद् व्याकरणस्य परम्परा अस्ति एव। ऐन्द्रिय, चान्द्र, कौमार, छन्द एवं प्रकारेण व्याकरणपरम्परा एव वर्तते एव। अतः सम्यक् उत्तरम् अत्र वदामः चेत् अत्र सम्यक् उत्तरं भवति छन्दव्याकरणं। तृतीयं प्रश्नं प्रति गच्छामः। सुभाषितात् एव प्रश्नः अस्ति जलबिन्दुनिपातेन क्रमशः पूर्यते डेस् इति अत्र भवेत् एव। घटः, झरः, नदी, शरः। सम्यक् उत्तरं भवति अत्र घटः इति। पूर्णं सुभाषितम् एवं भवति जलबिन्दुनिपातेन क्रमशः पूर्यते घटः सकर्मसर्वविद्यानां धनस्य च धर्मस्य च। अतः पूर्णं सुभाषितमपि भवन्तः स्मरणे अपि स्थापयन्तु। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति चयनात्मकश्रवणस्य अन्तर्गतं भवति। कः अधस्तनेषु चयनात्मकश्रवणस्य अन्तर्भुक्तः भवति? नूतनशब्दग्रहणं, बहुवारं श्रवणं, शान्तचित्तश्रवणं, बाधाहीनश्रवणं। सम्यक् उत्तराणि ये जानन्ति उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। चयनात्मकश्रवणस्य अन्तर्गतं कः भवति इति। अत्र सम्यक् उत्तरं भवति नूतनशब्दग्रहणं। नूतनशब्दग्रहणमेव चयनात्मकश्रवणस्य अन्तर्भुक्तः भवति। यथा शिक्षकः बहु किमपि वदति ततः वयम् एकम् अथवा बिन्दुद्वयमेव अस्माकं स्मरणे मध्ये स्थापयामः तदेव चयनात्मकश्रवणं भवति एव। अर्थात् नूतनशब्दः यदि कश्चन बालः शृणोति तदेव भवति चयनात्मकश्रवणम् इति। परवर्ती प्रश्नं पश्यामः। अनौपचारिकश्रवणं किम्? अनौपचारिकश्रवणं किं भवति? अनौपचारिकशब्दस्य अर्थं प्रारम्भिकसमये जानीमः। शब्दद्वयं भवति औपचारिकम् अनौपचारिकम्। औपचारिकम् इत्युक्ते यत् विषययुक्तं भवति, नियमयुक्तं यद् भवति तदेव भवति औपचारिकम्। अनौपचारिकम् इत्युक्ते किं? यत् विषयबहिर्भूतं भवति, विषयात् किञ्चित् भिन्नं भवति तदेव भवति अनौपचारिकम्। अतः प्रश्नः अत्र अस्ति अनौपचारिकं श्रवणं किम्? अत्र सम्यक् उत्तरं भवति विषय अतिरिक्तं परन्तु पाठ्यसम्बन्धि। यदि कश्चन विषयः किमस्ति विषयात् अतिरिक्तम् अस्ति, संस्कृतं पाठयामः किन्तु तत्र यदि विषयः किमस्ति सामाजिकविज्ञानसन्दर्भात् किञ्चित् अस्ति तदपि छात्रः यदि ग्रहणं करोति तद् किं भवति अनौपचारिकश्रवणम् इति भवति। अनौपचारिकं किन्तु पाठ्यसम्बन्धि अर्थात् विषय अतिरिक्तम् अस्ति किन्तु पाठ्यसम्पर्के अस्ति एव। अग्रे पश्यामः। षष्ठप्रश्नः। पृथिव्यां भाषाणाम् आद्यवाङ्मयप्रकाशः कः? समग्रसंसारे भाषायाः प्रथम आद्यवाङ्मयः कः अस्ति इति प्रश्नः अस्ति। आरण्यकं, रामायणम्, उपनिषद्, वेदः। चत्वारः प्रश्नाः सन्ति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति वेदः इति। वेदः पृथिव्याः भाषायाः आद्यवाङ्मयः भवति एव। अतः अत्र सम्यक् उत्तरं भवति वेदः इति। कः वेदः? प्रथम इत्युक्ते ऋग्वेदः, प्रथमगद्यात्मकवेदः यजुर्वेदः। गद्यशिक्षणसमये एतद् प्रश्नम् आगच्छति। अतः प्रथमगद्यात्मकवेदः यजुर्वेदः। अस्तु अग्रे पश्यामः। परवर्ती प्रश्नं पश्यामः। कः वाक्यपदीयकारः? वाक्यपदीय यद् ग्रन्थम् अस्ति तस्य रचनाकारः कः? पाणिनि, पतञ्जलि, कार्त्यायन, भर्तृहरि। सम्यक् उत्तरं यदि अत्र वदामः अत्र सम्यक् उत्तरं भवति भर्तृहरि एव वाक्यपदीयकारस्य रचनाकारः भवन्ति।
परवर्ती प्रश्नं प्रति गच्छामः। त्रिभाषासूत्रं कस्मिन् वर्षे प्रणीतं? 1954, 1956, 55, 57। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। त्रिभाषासूत्रम् अस्माकं 1956 तमे वर्षे प्रचलनं भवति। यतो तस्मात् पूर्वमेव 1954 तमवर्षे मुद्दालियर् आयोग अथवा माध्यमिक शिक्षा आयोगः एव स्वस्य प्रतिवेदने वदति संस्कृतम् एका भाषा अस्ति, या भाषा सर्वान् एकत्रीकृत संस्थापयति, अतः संस्कृतभाषां विद्यालयस्तरे पाठनीयम्। अतः तदनन्तरं 1956 तमवर्षे एव संस्कृत आयोगस्य निर्माणं भवति। संस्कृत आयोग एव त्रिभाषासूत्रे अधिकं बलं ददाति, अनन्तरं त्रिभाषासूत्रं सम्पूर्णभारतवर्षे कार्यकारी भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नम् अस्ति, किं भाषणकौशलं न भवति? एतेषु कः भाषणकौशलं न भवति? सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। उच्चारणशिक्षणं, सम्भाषणाभ्यासः, भाषणदक्षता, भावग्रहणीयता। सम्यक् उत्तरं यदि वदामः एकवारं तर्हि सम्यक् उत्तरम् अत्र भवति। चतुर्थविकल्पः एव अस्माकं भावग्रहणीयता एव भाषणकौशलस्य अन्तर्भुक्तो न भवति। इति भावग्रहणीयता किम् अस्ति? श्रवणकौशलं पुनश्च पठनकौशलस्य अन्तर्भुक्तो भवति। किन्तु अन्ये ये सन्ति, उच्चारणशिक्षणम् आवश्यकता भवति भाषणकौशले, पुनश्च भाषणदक्षता अपि आवश्यकता अस्ति, सम्भाषणस्य अभ्यासः अपि भाषणकौशलस्य अन्तर्भुक्ता भवन्ति, किन्तु भावग्रहणीयता भाषणकौशलस्य अन्तर्भुक्तो नास्ति। अतः सम्यक् उत्तरम् अत्र भवति भावग्रहणीयता। भावग्रहणीयम् अर्थात् विषयग्रहणं। विषयग्रहणं वयं श्रवणं द्वारा भवति, पुनश्च पठनं द्वारा भवति। विषय अभिव्यक्ति भाषण लेखन द्वारा भवति। परवर्ती प्रश्नं प्रति गच्छामः। ओडिशा राज्ये षष्ठश्रेणीतः संस्कृतशिक्षा प्रचलनस्य वर्षम्, अर्थात् सामान्यरूपेण षष्ठश्रेणीतः संस्कृतशिक्षा कदा प्रारम्भः भवति इति प्रश्नः अस्ति। 2007, 9, 8, 10। यदि सम्यक् उत्तरं यदि अत्र वयं पश्यामः, अत्र सम्यक् उत्तरं भवति 2010 तमवर्षे, 10+2 वर्षे एव षष्ठश्रेणीतः एव संस्कृतशिक्षां प्रचलति। पुनश्च 11 मध्ये सप्तमश्रेणीतः प्रचलति। अत्र यदि पुस्तकानां विषये चर्चां कुर्मः, षष्ठश्रेणीमध्ये यत् पुस्तकम् अस्ति तस्य नाम भवति संस्कृतकलिका प्रथमभागः इति। बहुजनाः वदन्ति संस्कृतकलिका सप्तमश्रेणीमध्ये अस्ति, किन्तु अत्र सम्यक् उत्तरं भवति षष्ठश्रेणीतः एव संस्कृतकलिका अस्ति, पुनश्च तस्य द्वितीयभागः सप्तमश्रेणीमध्ये अस्ति। परवर्ती प्रश्नं प्रति गच्छामः। लिखनप्रणाली छात्राणां किं वर्धयति? श्रवणशक्तिं, स्मरणशक्तिं, पठनशक्तिं, भाषणशक्तिं। लेखनेन छात्राणां किं वर्धति इति प्रश्नः अस्ति सामान्यरूपेण। लेखनेन श्रवणशक्तेः वृद्धिः अथवा स्मरणशक्तेः, पठनशक्तेः अथवा भाषणशक्तेः। सम्यक् उत्तरम् अत्र भवति स्मरणशक्तेः वृद्धिः भवति। यदि वयं लिखामः तर्हि लेखनेन अस्माकं स्मरणशक्तेः वृद्धिः भवति। प्रारम्भिकसमये श्रवणेन किञ्चित् वयं ज्ञानाहरणं कुर्मः, कथनेन अपि किञ्चित् वृद्धिः भवति, अभिव्यक्तिकौशलस्य विकासः भवति। पठनेन इतोपि किञ्चिदेव ज्ञानस्य वृद्धिः भवति। ये खलु मन्दबुद्धिनः छात्राः सन्ति, ते खलु यदि पठनापेक्षया यदि एकवारं तदेव विषयं यदि लिखन्ति, तेन एव तेषाम् अधिकज्ञानस्य वृद्धिः भवति। अतः अत्र सम्यक् उत्तरं भवति लिखनप्रणालीद्वारा छात्राणां स्मरणशक्तेः वृद्धिः भवति इति। परवर्ती प्रश्नं प्रति गच्छामः। कस्मिन् वर्षे ओडिशा सर्वकारेण प्राथमिकशिक्षकाणां कृते संस्कृतप्रशिक्षणं पुनः आरब्धम्? कदा एव पुनश्च प्राथमिकशिक्षकाणां कृते किञ्चित् अत्र सम्यक् रूपेण अवगच्छन्तु प्रश्नं। बहुजनाः अत्र किञ्चित् कन्फ्यूस् मध्ये भवन्ति। कदा आरभ्य ओडिशा सर्वकारः प्राथमिकशिक्षकाणां कृते संस्कृतप्रशिक्षणम् आरम्भं करोति इति प्रश्नः अस्ति। 2010, 13, 11, 12 एतेषु विषयेषु किञ्चित् स्पष्टतां करोमि अहम्। अत्र पश्यन्तु 2010 मध्ये 4 वर्षाः महत्त्वपूर्णाः सन्ति। 2010 मध्ये षष्ठीकक्षातः संस्कृतशिक्षा प्रारम्भः भवति। 11 मध्ये सप्तमीतः भवति। 12 वर्षे एव जगन्नाथविश्वविद्यालये संस्कृतशिक्षायाः प्रारम्भः भवति। 2013 मध्ये एव प्राथमिक अर्थात् डीलेट् यत् अस्ति अस्माकं सिटी छात्राः, तेषां कृते एव संस्कृतशिक्षणस्य एव प्रारम्भं भवति एव, प्रशिक्षणं प्रारम्भः भवति। अतः सम्यक् उत्तरं भवति 2013 इति। पुनरेकवारं अत्र स्पष्टतां करोमि। 2010 मध्ये षष्ठीकक्षा, 11 मध्ये सप्तमीकक्षा, 12 मध्ये जगन्नाथविश्वविद्यालये शिक्षाशास्त्री, 13 मध्ये सिटी इति विभागे एव संस्कृतप्रशिक्षणम् आरम्भः भवति। सम्यक् उत्तरम् अत्र 2013 भवति। परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतस्य नामन् शब्दः जर्मनी भाषायाः किं? नामिन्, नामिन्,
नेम नेम सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति 2016 तमे वर्षे एव अयं प्रश्नः आसीत् एव। अहं तदापि परीक्षां दत्तवान्, लिखितवान् परीक्षायाम्। अत्र सम्यक् उत्तरं भवति नामीन् इति एव। इति नेम् आङ्ग्लभाषया अस्ति, नामीन् एव लाटिन् भाषा एव वर्तते। अतः सम्यक् उत्तरं भवति अत्र प्रथमविकल्पः एव। परवर्ती प्रश्नं पश्यामः। क्षणमेकं। परवर्ती प्रश्नः अस्ति कस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। प्रश्नः अस्ति कस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। विकल्पाः सन्ति पुराणस्य, सङ्गीतस्य, साहित्यस्य, भारतस्य। सम्यक् उत्तरम् अत्र भवति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। सम्यक् उत्तरं क्षणमेकं। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा इति सम्यक् उत्तरं भवति एव। परवर्ती वाक्यं प्रश्नं प्रति गच्छामः। सूत्रं किम् इति प्रश्नः अस्ति। सूत्रम् इत्युक्ते किं? विश्लेषणं, विक्षिप्तस्य संक्षेपः, संक्षेपस्य विक्षिप्तः, अव्याख्या, चत्वारि विकल्पाः सन्ति एव। सम्यक् उत्तरं यदि एकवारं वयम् अत्र चर्चां कुर्मः, अत्र सम्यक् उत्तरं भवति विक्षिप्तस्य संक्षेपः एव भवति सूत्रम्। सूत्रे किं भवति? विशालकाय सूत्रमस्ति, शुद्ध्युपास्य इति एकं सूत्रमस्ति, अथवा एचो एयावः इति सूत्रमस्ति। अत्र सूत्रस्य व्याख्यां यदि कुर्मः चेत् बहु दीर्घं भवति। ए ऐ अस्ति, तत्र ए ऐ स्थाने अय आय भवति, औ औ स्थाने अव आव भवति, एवं व्याख्यां भवति, विक्षिप्तं भवति, तस्य संक्षेपरूपमेव भवति सूत्रमेव। परवर्ती प्रश्नः अस्ति श्लोकस्य अन्वयः कवितायाः अर्थप्रकाशः, गद्यरूपेण प्रकाशः, पदानां सन्धिविच्छेदः, समस्तपदविभक्तीनां निरूपणम्। यदि सम्यक् उत्तरं यदि अत्र वयं चर्चां कुर्मः तर्हि सम्यक् उत्तरम् अत्र भवति गद्यरूपेण प्रकाशः। यदि श्लोकः भवति, सुभाषितं भवति, प्रहेलिका भवन्ति, कविताः या कापि भवतु, यदि तस्य यदि गद्यरूपम् अन्वे यदि कुर्मः तत्र किं भवति? गद्यरूपेण एव तस्य प्रकाशनं भवति, अन्यं किमपि नास्ति। तत्र केवलं गद्यरूपेण प्रकाशनम् एव भवति श्लोकस्य अन्वयः। परवर्ती प्रश्नं प्रति गच्छामः। मार्क्स् मुलार् 1857 मीते ख्रीष्टाब्दे कस्य प्रकाशनं कृतं? जानीमः वयम् 1857 तमवर्षे मार्क्स् मुलार् महोदयः ऋग्वेद अथवा यजुर्वेद, सामवेद, अथर्ववेद, सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति। मार्क्स् मुलार् कस्य अनुवादं करोति? अत्र सम्यक् उत्तरं भवति ऋग्वेदस्य एव मार्क्स् मुलार् महोदय 1857 तमवर्षे एव आङ्ग्लभाषया एव अनुवादं करोति। परवर्ती प्रश्नं प्रति गच्छामः। चाणक्य आदि प्रणीतं किं शास्त्रं सामाजिकमूल्यबोधस्य उदाहरणं जागरणं करोति? गीतिशास्त्रं, नीतिशास्त्रं, पुनश्च रीतिशास्त्रं, भक्तिशास्त्रं। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अतः सम्यक् उत्तरं भवति नीतिशास्त्रं। चाणक्यादि प्रणीतं नीतिशास्त्रमेव सामाजिकमूल्यबोधस्य जागरणं करोति। चाणक्यरचितं नीतिशास्त्रं भवतु, अर्थशास्त्रं, एतेषां महत्त्वम् इदानीम् अपि समाजे अस्ति। अतः इदानीम् अपि जनाः एतेषाम् अध्ययनं कुर्वन्ति। अतः नीतिशास्त्रम्, अर्थशास्त्रम् एतेषां महत्त्वं समाजे सम्प्रति अपि अस्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। भाषापरिवारस्य शतं वर्गमध्ये अन्तर्भुक्ता जर्मनी भाषा, पुनश्च ग्रीक् भाषा, अत्र क इत्यस्य लोपः अभवत् टङ्कणकारणात्, ग्रीक् भाषा, इङ्ग्रजी भाषा, ईरानी भाषा। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र संशयः नास्ति एव, अत्यन्तः सरलः प्रश्नः अस्ति एव। भाषापरिवारसन्दर्भात् प्रश्नः अस्ति। ये केपि तत् सत्रं न दृष्टवन्तः, उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, गत्वा द्रष्टुम् अर्हन्ति एव। प्लेलिस्ट् अपि अस्ति, तत्रापि गत्वा द्रष्टुम् अर्हन्ति। सम्यक् उत्तरं यदि अत्र वदामः, भाषापरिवारस्य शतं वर्गे ईरानी भाषा आगच्छति। वर्गद्वयमस्ति, शतं वर्गः पुनश्च केण्टं वर्गः। केण्टं वर्गे मध्ये एव अस्ति जर्मनी भाषा, इङ्ग्रजी भाषा, ग्रीक् भाषा, एताः भाषाः सन्ति। किन्तु भाषापरिवार शतं वर्गे ईरानी भाषा एव प्रचलति एव। परवर्ती प्रश्नं पश्यामः। संस्कृतभाषायाः प्राचीनं रूपं किं? लौकिकशब्दः, ग्राम्यं, षण्डः, नागरम्। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं किं भवति? सम्यक् उत्तरं भवति छन्दः एव। संस्कृतभाषायाः प्राचीनं रूपं भवति छन्दः। परवर्ती प्रश्नं प्रति गच्छामः। कार्यकाले समुत्पन्ने एवं भूता विद्या न विद्या भवति। कंठस्था, गुरुगता, पुस्तकास्था, परागता। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति पुस्तकस्था। अर्थात् कार्यकाले समुत्पन्ने पुस्तकास्था विद्या
परोगते गतं धनम् आवश्यकसमये अपि कार्ये न आगच्छति। पूर्णं सुभाषितम् एकवारं वदामि। पुस्तकस्था या विद्या परौ हस्ते गतं धनं कार्यकाले समुत्पन्ने का सा विद्या किं तद् धनम् इति सुभाषितम् अस्ति एव। तस्मात् एव प्रश्नम् अस्ति। कार्यकाले अर्थात् आवश्यककाले यदि विद्या कुत्र भवति चेत् अस्माकं कार्ये न आगच्छति, सम्यक् उत्तरं भवति पुस्तकास्था। तथैव यदि वयं वदामः चेत् यदि वयम् अध्ययनं कुर्मः ओषष्टिनिमित्तं यदि सम्यक् रूपेण न पठामः तर्हि किं भवति, तदापि अस्माकम् उत्तम अङ्कान् न आगमिष्यति एव परीक्षामध्ये। अतः विद्या पुस्तके एव भवति, अतः सम्यक् रूपेण अध्ययनं करणीयमेव। परवर्ती प्रश्नः अस्ति, व्यावहारिकव्याकरणस्य परिचयात् अनन्तरं व्यावहारिकव्याकरणं किम् इति परिचितं भवति। प्रक्रियाव्याकरणं, छद्मव्याकरणं, पारिभाषिकव्याकरणं, तात्विकव्याकरणं। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति व्यावहारिकव्याकरणं भवति छद्मव्याकरणमेव। व्याकरणस्य पुनरेकवारं इतिहासं वदामि। ऐन्द्रिय, चान्द्रिय, कौस्तेय एवं प्रकारेण व्याकरणस्य परिवारः अस्ति एव। अन्ते आगच्छति छद्मव्याकरणं, तदेव भवति व्यावहारिकव्याकरणम् इति अपि प्रसिद्धम् अपि वर्तते एव। परवर्ती प्रश्नं प्रति पश्यामः। वेदस्य मुखं भवति छन्दः, निरुक्तं, ज्योतिषं, व्याकरणं। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। वेदस्य मुखं किं भवति? सम्यक् उत्तरम् अत्र भवति व्याकरणं। वेदस्य मुखं भवति व्याकरणं। परवर्ती प्रश्नं पश्यन्तु। 85-सप्तदशतममिते वर्षे गीतायाः आङ्ग्लानुवादं कृतवान्। एतेषु कः भगवद्गीतायाः आङ्ग्लानुवादं करोति? विलियम् जोन्स्, चार्ल्स् विल्किन्स्, जार्ज् फास्टन्, क्रित् महोदयः। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। श्रीमद्भगवद्गीतायाः आङ्ग्लानुवादं कः करोति इति प्रश्नः अस्ति। अत्र सम्यक् उत्तरं भवति चार्ल्स् विल्किन्स् महोदय एव 1785 अर्थात् 85 इति मिते वर्षे एव श्रीमद्भगवद्गीतायाः आङ्ग्ल अनुवादं कुर्वन्ति। केवलं श्रीमद्भगवद्गीता इति न, पञ्चतन्त्रहितोपदेशस्य अपि सः आङ्ग्ल अनुवादमेव करोति एव। सम्यक् उत्तरम् अत्र भवति चार्ल्स् विल्किन्स् महोदय। परवर्ती प्रश्नः अस्ति, पुनश्च तदेव प्रश्नः आगच्छति एव। भारतस्य प्रतिष्ठे द्वे इति वाक्यं कः उक्तवान्? सम्पूर्णवाक्यं पुनरेकवारं श्रावयामि। भारतस्य प्रतिष्ठेते संस्कृतं संस्कृति तथा। एतद् वाक्यं कः वदति? मार्क्स् मुलर्, विल्सन्, मोनियर् विल्मियन्स्, मैक्डोनाल्ड्। एतद् मैक्डोनाल्ड् एव डोनाल्ड् इति मैक्डोनाल्ड् इत्यस्य एव निर्माता अस्ति। अस्तु, सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं किं भवति? अत्र सम्यक् उत्तरं भवति विल्सन् महोदय एव। विल्सन् महोदय एव अनन्तरं वदति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा इति वाक्यं वदति। परवर्ती प्रश्नं प्रति गच्छामः। श्रीजगन्नाथसंस्कृतविश्वविद्यालये शिक्षाशास्त्रविभागस्य शुभारम्भवर्षं कस्मिन् वर्षे श्रीजगन्नाथसंस्कृतविश्वविद्यालये संस्कृतशिक्षाशास्त्रविभागस्य आरम्भः भवति? 2009, 11, 10, 12। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। सम्यक् उत्तरं वदामि। अत्र अहं 2010 मिते वर्षे षष्ठश्रेणीकक्षातः संस्कृतशिक्षणस्य आरम्भः भवति। पुनश्च 11 मध्ये सप्तमीकक्षातः। अतः अग्रे अपि संस्कृतशिक्षकाणां अर्थात् प्रशिक्षितसंस्कृतशिक्षकाणाम् आवश्यकता विद्यालयस्तरे अस्ति इति धिया 2012 मिति वर्षतः एव किं भवति? जगन्नाथसंस्कृतविश्वविद्यालये शिक्षाशास्त्रविभागस्य आरम्भः भवति। किन्तु मूलभूतरूपेण यदि पश्यामः चेत् मुख्यलक्ष्यं किम् आसीत्? 2010 मिते वर्षे पुनश्च NCF 5 RTE 2010 अत्र एव उल्लिखित आसीत् यत् प्रशिक्षितशिक्षकाणां नियुक्तिः शिक्षाक्षेत्रे भवतु। अतः तदर्थं केन्द्रसर्वकारः 2011 मिते वर्षे एव आदेशं ददाति राज्यसर्वकाराणां कृते। केवलं BEd ये कृतवन्तः तेषामेव नियुक्तिः भवतु विद्यालये। अतः 2012 मिते वर्षे एव जगन्नाथसंस्कृतविश्वविद्यालये शिक्षाशास्त्रविभागस्य आरम्भः भवति। एतत् सम्यक् उत्तरं भवति 2012 इति। पुनश्च 13 मध्ये प्राथमिकस्तरे संस्कृतशिक्षकाणां नियुक्तिः भवति एव। इदानीं परवर्ती प्रश्नं प्रति गच्छामः। नाम इत्यस्य इङ्ग्राजीरूपं किम् अस्ति? नमन्, नेम्, नामिन्, नामिन्। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। यदि सम्यक् उत्तरम् अत्र भवति नेम् इति सम्यक् उत्तरं भवति। 2018 मध्ये एव प्रायः प्रश्नः आसीत्। यदि नामिन् इति पश्यामः तर्हि जर्मनी भाषा मध्ये एव एतद् अस्ति। सम्यक् उत्तरम् अत्र भवति नेम् एव इङ्ग्रजी भाषायाम् उच्चारणं भवति। परवर्ती प्रश्नं प्रति गच्छामः।
गुरु आदौ नियमपूर्वकपाठः बोधज्ञानं लब्धज्ञानम् आदर्शवाचनम् अनुवाचनं। सम्यक् उत्तरं तत्र किं भवति ये जानन्ति ते वक्तुम् अर्हन्ति एव। आदौ गुरु नियमपूर्वकं पठति तत् किं भवति? अयं प्रश्नः भवती प्रत्यक्षपद्धतितः एव अस्ति। प्रत्यक्षपद्धत्यां यानि अस्माकं कौशलत्रयम् अस्ति तत्रैव उल्लिखितः अस्ति। प्रारम्भिकसमये उपक्रमः, प्रस्तावना, प्रयोगः, उपक्रमः, उपस्थापना पुनश्च प्रयोगः, एवं प्रकारेण सोपानत्रयमेव इदानीं चलति। तत्र उपस्थापनासोपाने एव आगच्छति आदर्शवाचनम् अनुवाचनम्। अतः प्रारम्भिकसमये शिक्षकः किं करोति? आदौ नियमपूर्वकपाठः अर्थात् आदर्शवाचनम् अवगच्छन्ति, अनन्तरं छात्राः पठन्ति चेत् अनुवाचनं भवति। अतः सम्यक् उत्तरम् अत्र भवति आदर्शवाचनम् एव। परवर्ती प्रश्नं प्रति गच्छामः। प्रबन्धलेखः क्रियते श्रुतलेखनविधिना, अनुलेखनविधिना, प्रतिलेखनविधिना, रचनालेखनविधिः। यदि सम्यक् उत्तरम् अत्र वदामः, अत्र सम्यक् उत्तरं भवति प्रबन्ध अर्थात् रचना भवति। अतः सम्यक् उत्तरं भवति रचनालेखविधिः। प्रबन्धलेख कुत्र चलति इत्युक्ते लेखनक्षेत्रे एव प्रबन्धलेखनविधिः प्रचलति। लेखनसन्दर्भे अस्ति चेत् सामान्यरूपेण वदामि, लेखनं तु चतुर्विधं भवति। प्रतिलेखः, अनुलेखः, श्रुतलेखः, रचनालेखः वा रचनालेखः, एवं प्रकारेण चत्वारः एव इदानीं प्रचलन्ति। परवर्ती बिन्दुं प्रति गच्छामः। अक्षरस्य अनुकरणेन विहितः लेखः, अक्षरस्य अनुकरणेन विहितलेखः कः लेखः भवति? अनुलेखः, प्रतिलेखः, श्रुतलेखः, रचनालेखः। सम्यक् उत्तरं यदि वदामः चेत् अत्र सम्यक् उत्तरं भवति अक्षरस्य अनुकरणम् अनुलेखः एव। प्रतिम् अक्षरं यथा अस्ति तथैव लेखनं प्रतिलेखः भवति। यथा छात्राः किं कुर्वन्ति? अनुलेखं हस्तलिपि भवति। हस्तलिपिं जानन्ति इति वदामि, अत्र किञ्चित् स्पष्टतां करोमि। अनुलेखः कुत्र भवति? हस्तलिपि भवति। सुन्दरहस्ताक्षरनिमित्तं हस्तलिपि भवति। उपरि केचन वर्णाः सन्ति, अधोभागे तथैव दृष्ट्वा लेखनीयं, तदेव अस्ति हस्तलिपि। द्वितीय अस्ति प्रतिलेख। प्रतिलेख कुत्र चलति? शिक्षकः वदति पुस्तकं पश्यतु, पुस्तकात् एकं पाराग्राफ् अथवा एकं पृष्ठं विलिख्य खातिका मध्ये आनयन्तु, तद् भवति प्रतिलेख। श्रुतलेखः अर्थात् शिक्षकः केवलं वदति, छात्राः श्रुत्वा लिखन्ति, तदेव भवति श्रुतलेखः। अन्ते रचनालेखः अर्थात् स्वस्य भावप्रकटनाय या विधिः प्रचलति तदेव भवति रचनालेखः इति। एते केचन एव सुलेखस्य एव विभक्ताः सन्ति। अत्र सम्यक् उत्तरं भवति अक्षरस्य अनुकरणविहितलेखः अनुलेखः एव। एते एव केचन अत्यन्तं महत्त्वपूर्णप्रश्नाः आसन्, येषां विषये वयम् अत्र चर्चां कृतवन्तः। आशा करोमि भवन्तः अपि सकुशलम् एतेषु विषयेषु अपि अध्ययनं कृतवन्तः। तर्हि मित्राणि, पुनः मिलामः आगामि सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।